श्रीपुत्रप्राप्त्यष्टकम्। प्रह्लादवरदं श्रेष्ठं राज्यलक्ष्म्या समन्वितं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। भरद्वाजहृदयान्ते वासिनं वासवानुजं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। सुश्रोण्या पूजितं नित्यं सर्वकामदुघं हरिं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। महायज्ञस्वरूपं तं गुहायां नित्यवासिनं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। कृष्णातीरविहारं तं कृष्णां रक्षितवान् स्वयं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। यममोहितक्षेत्रेऽस्मिन् नित्यवासप्रियं परं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। चक्रिणा पूजितं सम्यक् चक्रिणं सर्वतोमुखं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। योगानन्दं नित्यानन्दं निगमागमसेवितं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिम्। सुतं देहि सुतं देहि सुतं देहि। श्रीनृसिंहं हृदि ध्यात्वा मुक्कूर्नृहरिणा कृतं ये पठन्त्यष्टकं नित्यम् इष्टप्राप्तिर्भविष्यति।